श्रियः कांताय कल्याण निदगे निदगेर्तिनां श्रीवेंकट निवासाय श्रीनिवासाय ते नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये। हरिः ओम। श्री गोविंद गोविंद गोविंद। अद्य श्री भगवतो महापुरुषस्य श्री महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्थे श्री श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखंडे शताब्दे मेरोः दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेंकटाचले श्री श्रीनिवास स्वामिनः दिव्य सन्निधौ अस्मिन् देशे वर्तमानेन व्यावहारिक चांद्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये शुभ नक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टागाम अस्यां सुबतिदौ श्री श्रीनिवास स्वामिनः प्रीत्यर्थम मम గోత్రోద్భవస్య భక్తులందరూ కూడా మీ యొక్క గోత్రం చెప్పుకోవాలి. నామధేయస్య ఇప్పుడు మీ పేరు చెప్పుకోవాలి. ధర్మపత్ని సమేతస్య ఇప్పుడు మీ భార్య పేరు చెప్పుకోవాలి. సహ కుటుంబానాం ఇప్పుడు కుటుంబ సభ్యుల పేర్లు కోరికలను ప్రార్థనలను స్వామివారికి విన్నవించుకోవాలి. सह कुटुंबानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याणां अभिवृद्ध्यर्थं
ಧರ್ಮಾರ್ಥ ಕಾಮ್ಯ ಮೋಕ್ಷ ಚತುರ್ವಿಧ ಪುರುಷಾರ್ಥ ಫಲಸಿದ್ಧ್ಯರ್ಥಂ ಇಷ್ಟ ಕಾಮ್ಯಾರ್ಥ ಸಿದ್ಧ್ಯರ್ಥಂ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಸ್ವಾಮಿನಃ ಕರುಣಾಕಟಾಕ್ಷ ವೀಕ್ಷಣ ಪರಿಪೂರ್ಣ ಸಿದ್ಧ್ಯರ್ಥಂ ಲೋಕಕ್ಷೇಮಾರ್ಥಂ ಶ್ರೀಭೂಮಿನೀಲಾ ಸಮೇತಸ್ಯ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಸ್ವಾಮಿನಃ ಕಲ್ಯಾಣೋತ್ಸವಂ ಶ್ರೀ ವೈಖಾನಸ ದಿವ್ಯ ಆಗಮೋಕ್ತ ಪ್ರಕಾರೇಣ ಅಹಂ ಆಚಾರ್ಯ ಮುಖೇನ ಕಾರಯಿಷ್ಯೆ ಸರ್ವಂ ಶ್ರೀ ಶ್ರೀನಿವಾಸಾರ್ಪಣಮಸ್ತು. शुक्लां बलधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे देङ्ग्रेकं स्मरामि श्रौतस्मार्तादिकं कर्म निखिलं येन सूत्रतं तस्मै समस्तवेदार्थविदे विकनसे नमः. श्रीलक्ष्मीवल्लभां विकनो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां भगवतो बलेन भगवतो वीर्येण भगवतस्तेजा भगवतः भगवतानुगृहीतो भगवतानुध्यातो भगवन् ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवानुन्नितां प्राणानागम्य अस्यां श्रोतो श्रीभगवदाग्नगा भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थं वसुदेव देवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य शेषाचलनिवासिनः श्रीभूमिनीला समेत श्री श्रीनिवासस्वामिनः प्रीत्यर्थं श्रीवैकानसभगवच्छास्त्रोक्तमार्गेण लोककल्याणार्थक्रियमाण वैवाहिकमहोत्सवकर्माङ्गं सद्योगकर्माङ्गं रक्षाबन्धकर्माङ्गं औपासनाग्नौ आघारकर्माङ्गं माङ्गल्यर्णकर्माङ्गं प्रधानहोमकर्माङ्गं पादहोमकर्माङ्गं सर्वोपकरणसिद्ध्यर्थं प्रत्यर्थं सर्वत्र प्रोक्षणार्थं पुण्यावाचनं करिष्ये. आदौ विश्वक्सेनाराधनं करिष्ये. अदङ्गं करकाराधनं करिष्ये. ओं धारायु सप्तसुतमानुशेषो सारात्सारेत्सु परिपूरितेषु अवगणमृताश्रुतां सुरगं शर्मा हितमवशिवा श्रुतमा शान्ता शन्तमा शुभा श्रुतमा पूता पुतमा पुण्या प्रणतमा मेद्या मेतमा अमृता अमृतसाः पूता ब्रह्मपवित्रेण पूता सूर्यस्य रश्मिः ओं एते शतं वरुणगे सहस्रं विघ्निका पाठावता पुरुत्रा तेभ्यः देवामजन्तवरस्वस्य हरके पाञ्चभूतिकमवाहयामि जलेवरणमवाहयामि प्रदेशमवाहयामि रक्ताम्बरमवाहयामि हरस्पतिमवाहयामि वरुणाग्रमः इदमासनं वरुणाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचरणीयं समर्पयामि वरुणाग्रमः पुण्यपुष्पैः पूजयामि वरुणाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि वरुणाग्रमः सर्वोपचारान् समर्पयामि विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं जगापतिं शृङ्गकेतं सुपुष्परथवाहनम् ॐ आग्नेयोगस्मात् प्रजामहेत्ता विश्वे सुधात्वं मगितोऽनुशम्भो वरयन्तदत्तां प्रेषामधीशोपदानामनादिः यामेशस्तां दयितां दधातो पद्माकारमण्डले ॐ शक्सेनमवाहयामि शान्तमवाहयामि हरमवाहयामि
अमितमावाहयामि नित्यानभागनमावाहयामि तत्पत्नीं सूत्रोतिमावाहयामि आनेजगामावाहयामि विश्वक्सेनागणमः इदमासनं विश्वक्सेनागणमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनागणमः पुण्यपुष्पैः पूजयामि विश्वक्सेनागणमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि विश्वक्सेनागणमः सर्वोपचारान् समर्पयामि समन्याहं वाचयिष्ये वाच्यतां न्याहं करोमि परुष्मा वसुधप्रोक्षतम् अस्तो प्रजापतिप्रगतां प्रगतां भगवान् प्रजापतिः साम्यन्तघोरान् साम्यन्तपापान् साम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि साम्यन्तघोरान् साम्यन्तपापान् साम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि साम्यन्तघोरान् साम्यन्तपापान् साम्यन्त्वादीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि अतो देवा अवन्तनागतो विष्णुर्विचक्रमे पृथिव्या सप्तताभिः इदं विष्णुर्विचक्रमे त्रेधानदते पदं समोढमस्य भागं सुरे त्रीणि पदाविचक्रमे विष्णुर्गोपा अदाभ्यः सोधर्माणि धारयन् विष्णोः कर्माणि पश्य जगतो व्रतानि वस्पसे इन्द्रः सगज्जः सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवि वचक्षुराततं तद्विप्रासो पण्यवो जाग्रवाकं वस्विन्दते विष्णोर्यत्परमं पदं भद्रं विसृणुगामदेवा भद्रं पश्येमाक्षविदत्राः स्तरैरङ्गैः सुष्ठुवाकं सस्तनोभिर्वशे मदेवगितं गिदागुः हुतमिण्डु शरदो अन्तिदेवागत्रानश्चक्राजरसं तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मद्यारीरिषताघुर्गन्तोः अदित्योऽन्तरिक्षमतिर्माता सविता सपुत्रः विश्वे देवा अतिथिः पञ्चजना मतिर्जलमृतनित्यं यत्पुण्यं नक्षत्रं तद्वर्वीषावभुषं यदा वै सूर्यपुदेति अध नक्षत्रं नयति यावत्सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते प्राणानागम्य अस्यां भवतो श्री श्रीनिवासमनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकणि पुण्यां भवन्तो भ्रवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो भ्रवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो भ्रवन्तो पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्धस्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टो प्राणानागम्य अस्यां भवतो श्री श्रीनिवासमनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकणि पुण्याहं स्वस्तिं भवन्तो भ्रवन्तो क्रमणे स्वस्ति पुण्यामस्तिं भवन्तो भ्रवन्तो क्रमणे स्वस्ति पुण्यामस्तिं भवन्तो भ्रवन्तो क्रमणे स्वस्ति वृद्ध्यास्महव्यै नमसोमसद्या मित्रं देवं तथेगन्नो अस्तो अनुराधानविषा वर्धयन्तः तदञ्जीविमृतस्वीराः प्राणानागम्य अस्यां भवतो श्री श्रीनिवासमनः वैवाहिकमहोत्सवकर्माङ्गं पुण्याकणि पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मरचितां पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मरचितां पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मरचितां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोगिष्टामयापुवस्तानभोज्यधातना आपो जनयिता जनः पवमानस्वर्जनः पवित्रविदर्शनिः व्यपूतासपुनातमां पुनन्तमादेव जनाः पुनन्तमनमोदिगां पुनन्त विश्व आगमः जतवेद पवित्रवते पवित्रेण पुनाहिमां शुक्रेण देवतीत्यद अग्ने कृत्वा क्रतुकं वृणो यत्ते पवित्रमक्षुषे अग्नेवतमन्तरां ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण देवेण च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्याघात् यस्यै भक्त्वे स्तनुवो वीतपुष्टाः तया समाद्येषो वयज्ञस्यापदगौरगीनां वैश्वानरसविर्मा पुनातो वातप्राणेने शिरोमगोभूः द्या वा पृथिवी पयसापयोभिः वृतावरी यज्ञिके मा पुनीतां बृहद्भिः सविदस्त्रिभिः वरजिष्ठैर्देवोन्नभिः आग्ने दक्षैः पुनाहिमां येन देवा अपुनतां येनापो दिव्यङ्गसः तेन दिव्येण ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरज्येति त्रिविसम्प्रतकम्बसं सर्वकं सभूतमश्नाति सवितं मातरिष्वणा पावमानीर्यो गज्येति त्रिविसम्प्रतकम्बसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमानी स्वश्चयनी पृथुगाकीपयस्वती प्रतिविसम्मृतोर्सः ब्राह्मणे शब्दकं विदं पावमानीर्दिशन्तरः इमं लोकमदो अमं कामान् समर्दयन्तुनः देवी देवैः समावृताः पवमानी स्वश्चगणे पृथुगाकीकृतस्थितः प्रतिविसम्मृतोर्सः ब्राह्मणे शब्दकं विदं येन देवा पवित्रेण आत्मानं प्रदेशदाः तेन सहस्रधारेण पवमान्यः प्रणन्तमां
प्राजापत्यं पवित्रं तदोद्यामकं हिरण्मयं तेन ब्रह्मविदोभयं भूतं ब्रह्म पुणीमहे इन्द्रस्सु नीति सगमापुनातो सोमस्वस्त्यावरुणः समीच्या यमो राजा पुरुणाविप्रातमां तदवेदामोर्जगञ्ज्ञापुनातो तच्छन्यो रामणीमहे गातुं विज्ञागां गातुं विज्ञमतगे दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातभेषजं षण्णो अस्तद्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। प्राच्यां देवार्तजो मार्जगन्तां दक्षिणागां द्विजमादाः पितरो मार्जगन्तां प्रतीत्यां दिशिग्रहा प्रसवो मार्जगन्तामुदीत्यां देस्या भवोषधगो बृहस्पतगो मार्जगन्तामूर्ध्वागां दशयज्ञः संवत्सरो यज्ञपधर्मार्जगन्ताम् अतो धराधरेर्नाघेभ्यो मार्जगन्ताम् अणोरणीयान् महतो महीयानात्मा गुहागां निगतो सृजन्तोः तमकृतं पश्यति वेतशोको धातुप्रसादात् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्ताच्युतः समितः सप्त जिह्वान् सप्त इमे लोकाय रुचरन्ति प्राणा गुहासगां निगताः सप्त सप्ताम् अतः समुद्राकरयः सर्वेऽस्मान् स्यन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधगौरसाश्च येनैष भूतस्तुष्टत्यन्तरात्मा ब्रह्मा देवानां पदवी कवीनां षड्विप्राणां मगिषो मृगाणां सेनो गृध्रा नागस्य दर्पणानागं सोमपवित्र मर्त्ये तिरेभन्ने पूर्णाग्रमः वृषभसेनाग्रमः पुनःपाद्यं पुनर्घ्यं पुनराचरणीयं समर्पयामि यदा सुगन्धास्थानं प्रतिष्ठापयामि सुमनार्थं क्षेमाय पुनरागमन सहस्री समवाहयामि अनंतमवाहयामि नागराजमवाहयामि
शेषाग्रमः इदमासनं शेषाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि शेषाग्रमः पुण्यपुष्पैः पूजयामि शेषाग्रमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि शेषाग्रमः सर्वोपचारान् समर्पयामि ओं स्वस्ति नो विमीतामस्तु नामकः स्वस्ति देवेन्द्रनर्वणः स्वस्ति पूषा सुरोधातनः स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तगे पूर्वामहे सोमं वस्ते भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तगे स्तग आदित्यासो भवन्तु नः विश्वे देवानो अद्यास्तगे वैश्वानरो वसुरग्निः स्वस्तगे देवास्तगे स्वस्ति नो रुद्रपात्तं हासः स्वस्ति मित्रावरुणा स्वस्ति पद्ये रेवती स्वस्ति नगीन्द्रश्चाग्निश्च स्वस्ति नो ओदिते कृधि स्वस्ति बन्धा मनोचरेम सूर्या चन्द्रमसा आविवा पुनर्तदताग्नता जानता सङ्गमे महे स्वस्सगनं तार्क्षमरिष्ठणे भद्भूतं वागसं देवतानाम् असुरग्नमिन्दसकं समत्सो बृहद्यसोणाविमिवारुहेम अं होमुच वाङ्गिरसङ्गयं च स्वस्त्यात्रेयं मनसा च तार्क्षं प्रैतवान् शरणमृपद्ये सम्भादे शपगन्नोऽस्तु शुभगुं शुभम्
तां मय्या क्षीरस्तु मयि देवहूतिः देव्या होतारावन्तपूर्वेरिष्टास्याम धर्वासुवीराः उद्दन्यमानमस्य अमेद्यं उपाप्मणिमानस्सगन्तो सुमानसन्नो माता पृथिवी तोकसाता तत्सुतुर्वरेण्यं भर्गो देवस्य धीमहि प्रचोदयात् गतप्रतीको गतजो निरग्निर्गतमस्यान्नं गतपृषस्वासहितो वहन्ति गतन्तुवंसिकतायक्षुदेवान् आयुर्ताग्ने हविषोरुषाणो गतप्रतीको गतयो निरेधि गतं ते सभ्यं तदेव सर्वदक्षादिमं हवितरमुन्यस्वान् देवसवितप्रसवान् तत्सुतुर्वरेण्यं भर्गो देवस्य धीमहि प्रचोदयात् ब्रह्मज्ञानं प्रथमं पुरस्तावधि मदस्तुरुतो वेद आवः स भूत्न्यापमास्य विष्टादुश्चन्द्रस्यवः ॐ ब्रह्मा नमवाहयामि प्रजातमवाहयामि हिरण्यगर्भमवाहयामि पितामहमवाहयामि सोमोधेनकं सोमो अर्वन्तमासकं सोमो वीरं कर्मण्यं ददातो साधन्यं वितत्यकं ददास्मै ॐ सोमवाहयामि यज्ञाङ्गमवाहयामि इदमासनं ब्रह्मसोमादिभ्यो नमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि ब्रह्मसोमादिभ्यो नमः पुण्यपुष्पै पूजयामि ब्रह्मसोमादिभ्यो नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि ब्रह्मसोमादिभ्यो नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि समप्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयत्तन्नाकस्य पृष्ठे यजमानोऽस्तु सप्तऋषीणागं सुकृतान् मित्रलोकस्तत्प्रेमं यज्ञं यजमानं च देहि ॐ प्रोक्ष सात्रादादावमादाय पवित्रे स्तो वैष्णव्ये स्तो यज्ञे स्तो वायुपूते स्तो विष्णोर्मणसा पूते स्तो यज्ञस्य पावने स्तः अंतरिक्षागत्वान् दिव्यैत्वान् कोषागत्वान् आदित्यव्यञ्जनमसि पूर्णान् भगन्तास्त्रणामि आदस्तं देवेभ्यः विष्णोस्तूपोऽसि दक्षिणतो विष्णोस्तूपोऽसि उत्तरतो विष्णोस्तूपोऽसि पश्चिमतो विष्णोस्तूपोऽसि विष्णुमवाहयामि महाविष्णुमवाहयामि सदा विष्णुमवाहयामि कपिलमवाहयामि सुतासि गतासि सदासि तारुणासि वान्पत्यो देवेभ्यः छन्दस्वान् तद्व्यापो ब्रह्मन्नवं यजमानवाचं यच्च सोमावप्रणेष्यामि यजमानवाचं यच्च प्रणययज्ञं देवतावर्धयत्तन्नाकस्य पृष्ठे यजमानोऽस्तु सप्तऋषीणाकं सुकृतां मित्रलोकस्तत्रेवं यज्ञं यजमानं च देहि ॐ प्रणय संविषन्तां ऋषपात्राणि देवगत्यागी दक्षिणप्रणतो ब्राह्मण दीप्तेन प्रजामवाहयामि ब्रह्माणमवाहयामि इन्द्रमवाहयामि अग्निमवाहयामि सोमवाहयामि अग्निशोमानवाहयामि ब्रह्माणमवाहयामि इन्द्रमवाहयामि वसूनवाहयामि मृतमवाहयामि रुद्राणवाहयामि आपवुपस्पृश्यां श्रीविष्णुमवाहयामि रुपस्पृमवाहयामि मित्रमवाहयामि वरुणमवाहयामि आदित्यानवाहयामि अश्विनामवाहयामि पूषणमवाहयामि कृष्णमवाहयामि अग्रे सोमवाहयामि उपासस्वान् देवान् देवानावाहयामि आद्यपात्रे नृपामि इंद्राय नृपामि ऋद्भ्यो नृपामि वरुद्भ्यो नृपामि रुद्रेभ्यो नृपामि आपावुपस्पृश्यां श्रीविष्णु नृपामि वसुदेव नृपामि पिताय नृपामि प्रणाय नृपामि आदित्येभ्यो नृपामि अस्यभ्यां नृपामि पूष्णे नृपामि कक्षाय नृपामि नृपामि औपासज्ञ नृपामि श्रेयेभ्यो देवेभ्यो सर्वदेवेभ्यो नृपामि आज्यं प्रदर्शयामि चरं प्रदर्शयामि अग्ने ज्योतिरसि समिधस्वाहा अमरं शिवा नमसि अन्तरं वक्षान्तरिता आराधयः प्रत्युष्टकं रक्ष प्रत्युष्टा आराधयः त्रिपदस्थापनात् तच्छिद्यवेतेन सूर्यस्य स्वाहा वाक्पदस्थापनात् तच्छिद्यवेतेन सूर्यस्य स्वाहा देवस्थासवितापनात् तच्छिद्यवेतेन सूर्यस्य स्वाहा करसम्पूर्णवा समिधो गृहीत्वा मूलाग्राभ्यां स्पर्शयित्वा अभ्यर्चान् अक्षतान् आद्य सर्वैः सन्तो इंद्राय नमः अग्नये नमः यमाय नमः ऋतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः सहोदसे नमः अजनाप्रवे नमः नर्यापसे नमः अन्तरासे नमः यज्ञपुरुषाय नमः अजरमन्यस्वा अजरमन्यस्वा स्वस्तिरमन्यस्वा देवसवितप्रसवान् ओम अगन्तयत्न आत्मदवेदस्थेनेभ्यः समर्दस्व तेऽर्थवर्धगतास्मान्मुत्तेनान्नाद्येन समेदय स्वाहा वायुव्याधाग्ने गान्तं प्रजापतये स्वाहा नैऋत्याधीशानाय स्वाहा
अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्यग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपौपस्या श्रीविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्वभ्यां स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा अक्षते सोमाय स्वाहा उपासनेज्ञाय स्वाहा स्वेभ्यो देवेभ्यो स्वाहा सवदेवेभ्य स्वाहा दर्व्याभिघार्याचरुं सावित्र्या गृहीत्वा चत्वा व्यागति ज्योति ओं भूस्वाहा ओं भवस्वाहा ओं शिवस्वाहा ओं भूर्भुवस्वस्वाहा स्थिरमगुस्तादेव सवितः प्रासाभिः प्रणनागम्यां श्री श्रीनिवासः वैवाहिकमहोत्सवकर्माङ्गमुपासनाग्नो आघारान्ते सदोषप्रायश्चित्तार्थम् अतो देवदेविष्णावतिर्घोष्ये अवितिर्मन्यस्व स्वस्तिर्मन्यस्व देवसविधः प्रसवान् ओं मतो देवा अवन्तनागता विष्णुर्विचक्रमे पृथिव्या विस्वाहा इदं विष्णुविचक्रमे त्रेधानदधे पदं समूढमस्यमागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अधाभ्यः भूधर्मान् धारयन् स्वाहा विष्णोः कर्माणि पश्यति गतो अवतानि पस्पसे इन्द्रस्य गज्जस्सखा स्वाहा तद्विष्णोः परमं पदकं सा पश्यन्ति सूरयः विवक्षरायुधग्गः स्वाहा अद्यप्रासो विपण्यवो जाग्रवागं वस्विन्दते विष्णोर्यत्परमं पदग्गः स्वाहा ओं भूस्वाहा ओं भवस्वाहा ओं शिवस्वाहा ओं भूर्भुवस्वस्वाहा अवतिर्मग्गुस्तादेव सवितः प्रासावीः దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు కన్నుల నిద్దురదీరా గక్కన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే పన్నీరందియరే పావడలు నందియరే గన్నన కాళాంజి దగ్గర బట్టరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే నగవులు నగుకొంటా నంటున లేచి కూచుండి కోగి కురులు దిద్దేరు ఒకరొకరు నగవులు నగుకుంటా నంటున లేచి కూచుండి పోగి కురులు దిద్దేరు ఒకరొకరు గగనత్తాలు చూపరి తతితో బాగాలీయరే గగనత్తాలు చూపరి తతితో బాగాలీయరే మొగరు
आतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानामूर्धभागे भूलोके भुवर्लोक सवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षण्लोकानाम् अधोभागे महानालागमानस्य पुण्यराजस्य देशस्य सहस्रपणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्याष्टदिग्दन्ते षण्डात्तण्डोत्तम्भिते अमरावती तेजोवती संयमनी रक्षोमती सिन्धुमती गन्धवत्यलकावती यशोवतीति अष्टदेवपुरी विराजते इन्द्राग्नेयमनिरुति वर्णवायुकुबेरगीशानाख्य अष्टलोकपालकपरिपालिते लोकालोकाचलवलगिते लवनेक्षुदिक्षिरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्बूप्लक्षकुशकृञ्जकसाल्मली पुष्कराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलय विन्द्यपारिगात्राख्य सप्तकुलपर्वत विराजते भारतकिं पुरुष हरिरावृतभद्राश्वकेतुमाल हिरण्यकर्णककुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे इन्द्रकसेरुताम्रकपस्ति पुन्नागन्धर्वसौम्यमरणभरताख्य नवकण्डानां मध्ये भरतखण्डे महासरोरुहाकार 50,000,000,000 भूमण्डले लक्षयोजनविस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवंती कुरुक्षेत्रनो मध्यरेखापुरदिग्भागे मेरोर्दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेङ्कटाचले सकलदेवता सन्निधौ मनेकजन्मसु इह जन्मनि च एतक्षणपर्यन्तं बाल्ययौवनकौमारवार्तकेषु नगसि प्रकाशे च आवर्त अनावृत्त महापातकादि समयुतक्षयार्धं दशपूर्वेषां दशापरेषां मध्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित धामातपसङ्घात कालसूत्रादिदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य श्रीहरुलोके निवासित्यर्थं द्विगुणीकृत अग्निष्टोमतरात्राप्तोर्याम सान्तमण भजवे पुण्डरीकाश्वमेधादि यतकृतो पुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यमिति चतुर्विधमोक्षफलसिद्ध्यर्थं श्रीदिकनो मुनीन्द्रमतानुसारिभिः भृग्वधर्मन्वदधिष्ठादिभिः दिव्य महर्षिभिरुक्त गृह्यधर्मशास्त्र पुराण विगस प्रतिपाद कन्यादान कल्पोक्त सकलफलावाप्यर्थं कन्यादानं करिष्ये अस्य श्रीमदादिनारायणस्य अनेककोटि ब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य सुदर्शन पाञ्चजन्यकौमोदकी नन्दकशार्ङ्गादि दिवपञ्चायुधरस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैकार्षगवच्छास्त्रोक्तमार्गेण आङ्गीर्षभारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्मुद भारद्वासगोत्रोद्भवस्य पंचव्यूहवेदेन प्रवर्तमानस्य परतत्त्वव्यूह अंतर्यामी अर्चावतारस्वरूपस्य श्री महाविष्णोः परब्रह्मणो नप्त्रे आङ्गीर्षभारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्मुद भारद्वासगोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थलैकारणभूतस्य श्री महाविष्णोः परवासुदेवशर्मणः पौत्राग आङ्गीर्षभारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्मुद भारद्वासगोत्रोद्भवस्य समस्तदेवता निकुटमकुटमनिगण विजृम्भित पादारविन्दस्य आर्चावद प्रद्युम्नावतारस्य श्री महाविष्णोः आदिनारायणशर्मणः पुत्राग आङ्गीर्षभारगस्पत्य भारद्वाजत्रगानुषयप्रवरान्मुद भारद्वासगोत्रोद्भवाग भक्तलोकपरिपालनाग किरीटहार केयूर दिव्याभरणभूषिताग श्रीवत्साङ्कितवक्षस्काग दिव्यकौस्तुभालङ्कृताग दिव्यपीताम्बरधराग दिव्यमाल्योर्शोभिताग प्रपन्नपारिजाताग निजावताराग स्वर्णगरुडवाहनारूढाग अचिन्त्याद्भुतनित्ययौवनस्वभावलावण्य तेजो रत्नाकराग सकल शाखाध्यागिनो अखिललोक पवित्रगोत्राग सुरनक्षत्रे मकररासौ जाताग श्री श्रीनिवास स्वामी परब्रह्मणे वराग भार्गवच्छमनाप्नुमान अरुवेदल पंचानुषयप्रवरान्वित भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं प्रातुनां
संसेवितवादारविन्दां श्रीमहाविष्णोः वक्षस्थलनिवासिनीम् आनन्दगुणात्मिकां मूलप्रकृतिरूपाम् उत्तरपुलिनक्षत्रे कन्यारासौ जातां भृगोः सङ्कल्पतनकां श्रीदेवीनाम्नीवां कन्यां वृणीमहे दास्यामि कास्यपावत्सारणैद्रुत्तगानुठगप्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सकलसुराङ्गना संसेवितपादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीम् अत्यन्तसौन्दर्यवतीं बहुश्यामलाङ्गी रेवती नक्षत्रे मीनरासौ जातां कश्यपप्रजापतेः सङ्कल्पधनकां भूदेवीनाम्नीवां कन्यां प्रणीमहे दास्यामि कन्याङ्गनकसम्पन्नां कनकाभरणैर्युतां दास्यामिष्टवेतुभ्यं ब्रह्मलोकजिगीषगा कन्यां स्वलङ्कृतां साध्वीं श्रीलागसमेतसे प्रयतोऽहं प्रगच्छामि धर्मकामार्थसिद्धये विश्वम्बरा सर्वभूता साक्षिणः सर्वदेवता इमां कन्यां प्रदास्यामि प्रीणात् कमलाभिः कन्यादानमुहूर्तस्य मुहूर्तोऽस्तु।
प्रजापतिः सोमगुं राजानमसृजत तन्त्रगो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अदः सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणं करोमि प्रजापतिः सोमगुं राजानमसृजत तन्त्रगो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत अदः सीता सावित्री भूदेव्यै नमः माङ्गल्यधारणं करोमि माङ्गल्यधारणमुहूर्तः सममुहूर्तोऽस्तु ज्ञातगो मम स्वाहा इमान् लाजानावपामि श्रुद्धिकरणान् मम तभ्यं च संवधनात् तदग्नेरुणमण्यताम् इयन्नार्यपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम
तुभ्यं च संवधनात् तदग्नेरनुमण्यताम् इयन्नार्यबभ्रूतेऽग्नौ लाजानावन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा ओम भू स्वाहा ओम भव स्वाहा ओम शिव स्वाहा ओम भूर्भुव स्वाहा अवितेरमग्गुस्तादेव सविदप्रासाभिः प्राणानागम्य अस्यां श्रूतो श्री श्रीनिवासनः वैवाहिकमुपासनाग्नो अज होमां ते दोष प्रायश्चित्तार्थं मतदुष्णावतिर्घोष्ये हृदयमुन्यस्वान् स्वस्तिर्मुन्यस्वान् देवसवितप्रसवान् ओं मतो देवा अवन्तनागतो विष्णुर्विचक्रमे पृथिव्या सतता विस्वाहा इदं विष्णुर्विचक्रमे त्रेधानदते पदं समूढमस्य भागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः उदर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यति गतो वृतानि वस्पसे इन्द्रस्य गच्छस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः द्विजक्षरायुधग् स्वाहा सद्यप्रासो विपण्यवो जाग्रवाकं वस्सविन्दते विष्णोर्यत्परमं पदग् स्वाहा ओं भू स्वाहा ओं भुव स्वाहा ओं शिव स्वाहा ओं भूर्भुव स्वाहा स्थिरमग्रस्तादेव सविदप्रासाभिः प्राणानागम्य अस्यां शूतो श्री श्रीनिवासनः वैवाहिकमहोत्सकर्माङ्गमुपासनाग्नो कवसाद्गुञ्जादुष्टादनोमङ्गरिष्ये हृदयमुन्यस्वान् स्वस्तिर्मुन्यस्वान् देवसविदप्रसवान् ओं उदस्य कर्मणो त्रिजन्तानि महाकरम् अग्नये स्वाहा अग्नये एण्णादाग स्वाहा अग्नयेन्नपदगे स्वाहा प्रजापदगे स्वाहा इन्द्राग स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टनमस्मै स्वाहा अग्नये सुष्टुकृते स्वाहा वास्तुपदे नमो वास्तुपदगे स्वाहा इष्टेभ्य स्वाहा मृदनिष्टेभ्य स्वाहा भेदं दृष्टै स्वाहा निष्कृत्यै स्वाहा दौराद्यै स्वाहा देवीभ्य स्वाहा तनोभ्य स्वाहा हृद्यै स्वाहा समृद्ध्यै स्वाहा समसमद्यै स्वाहा एतोषदिमहि स्वाहा मयिते स्वाहा यमस्य मे मृत्योर्मे पाक स्वाहा स्वाहा वायोर्दिमहि प्राणान्मे पाक स्वाहा ब्रह्मणो धीमहि बुद्धिं मे पाक स्वाहा ओं अग्निर्भुक्तग स्वाहा वेदिर्भुक्तग स्वाहा द्योर्भुक्तग स्वाहा पृथिवीभुक्तग स्वाहा अग्निर्जीर्णग स्वाहा वेदिर्जीर्णग स्वाहा द्योर्जीर्णग स्वाहा पृथिवीजीर्णग स्वाहा सप्तमे अग्ने समिधः सप्तजग्मा सप्तऋडगः सप्तधाम प्रयानि सप्तहोत्रा सुधात्मा गणन्ते सप्तगो नीरा प्रणस्वाकृतेन स्वाहा सुदानवित्राणनष्टभृतेन पूर्णमागतिञ्जुहागमनसा प्रजापतये स्वाहा आद्यशेषम् इन्द्रागजहोमि स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो द्यौस्त्रिपदो पृथिवीस्त्रिपदो ब्रह्माद्यास्तप्यन्ताम् देवताभ्यो नमः यथा सुखं यथा स्थलं प्रतिष्ठापयामि सपनार्थं पवित्रं मे भूयाः पूर्णमस्य पूर्णं मे भूयाः सर्वं मे भूयाः अक्षतमक्षत्ये स्वामी अमे श्रेष्ठाः प्राच्यां दक्षिणायां ईशां प्रदेश्यां ऊर्ध्वायाम् अधरायां पश्चिमतः परयोपनगां दक्षिणतः परयोपनगां उत्तरतः परयोपनगां पश्चिमतः विष्णोः सदनमसि दक्षिणतः विष्णोः सदनमसि सुद्यन्तां देवसदनं भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् आग्निमाकृतगोर्भूतिः आदित्यः सोमो नमः त्रयाकुशं जमदग्ने कश्यपस्य त्रयाकुशं यद्देवानां त्रयाकुशं तन्मे अस्मत्त्रयाकुशं सतागासं भूतिस्माते लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमाकृतगोर्भूतिः आदित्यः सोमो नमः त्रयाकुशं जमदग्ने कश्यपस्य त्रयाकुशं
यद्देवानां त्रगाकुशं तन्मे अस्तु त्रगाकुशं दीर्घागुत्मागा बलागा दतागा तदञ्च वर्तते त्रगाकुशम् आपो कृष्णामघाप्रवस्थानभूतेधातना आपो जनयताजनः यत्ते अग्ने तेजस्ते नाहं तेजस्वी भूया संयत्ते अग्ने वर्चस्ते नाहं वर्चस्वी भूया संयत्ते अग्ने हरस्ते नाहं हरस्वी भूया सन् मयि मेधां मयि प्रजां मयि यज्ञस्तेजो ददातु मेधां मयि प्रजां कृष्णार्पणमस्तु परमेण नमः सोमाय नमः पुनः पाद्यं पुनर्घ्यं पराचमनीयं समर्पयामि यथा सकं यथास्थं प्रतिष्ठापयामि सवनार्थं क्षेमाय पुनरागमनागच अन्ते नमः अग्नये नमः आज्योपहारं समर्पयामि अग्नये नमः आयुज्यवगच्छ ब्रह्मार्पणमस्तु सर्वं श्री श्री वनिलासमेत श्री श्रीनिवासार्पणमस्तु
పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. विना वेङ्कटेशं ननाथो ननाथः, सदा वेङ्कटेशं स्मरामि स्मरामि. हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ.